पार्वती पतये हर हर महादेव। ओम अथ जल पवित्रीकरणम। एक जने जल ले लीजिए, लोटे का जल, और सबके ऊपर सिंचन करते जाइए। ओम अपवित्रा पवित्रो वा सर्वावस्थांगतोऽपि वा या स्मरेत् पुण्डरीकाक्षं शवायाभ्यन्तरः शुचिः। ओम आत्मना पुण्डरीकाक्ष पुनान्तो, आत्मना पुण्डरीकाक्ष पुनान्तो, ओम आत्मना पुण्डरीकाक्ष पुनान्तो। तिराचमन्यम हस्तो प्रक्षालनम। अब 3 बार हाथ में जल लेकर के आचमन करें। ओम केशवाय नमः, ओम नारायणाय नमः, ओम माधवाय नमः, ओम गोविंदाय नमः। हस्तो प्रक्षालनम। आसन शुद्धिः। जिस आसन पे बैठे उनके चारों तरफ जल सिंचन करें। ओम स्योना पृथिविनो भवानि क्षराणि वेशनि दक्षाणः सप्रताः। ओम पृथ्वी त्वया धृता लोका देवी त्वं विष्णुनाधिता त्वं च धारय मां देवी पवित्रं कुरु चासनम्। ओम स्वस्ति तिलकं कुर्यात्। वो अष्टगंध है उसका तिलक करें। ओम स्वस्ति न इंद्र वृद्धस्रवाः, स्वस्ति नः पूषा विश्ववेदाः, स्वस्ति नस्तार्क्ष्यो अरिष्टनेमि, स्वस्ति नो बृहस्पतिर्दधातु। अक्षत पुष्पाणि कृत्वा हस्तमादाय। चावल पुष्प ले भगवान गणेश जी महाराज से अपनी मनोकामना की पूर्ति के लिए गणेश जी महाराज से प्रार्थना करें। ओम हरिः वम स्वस्ति न इंद्र वृद्धस्रवाः, स्वस्ति नः पूषा विश्ववेदाः, स्वस्ति नस्तार्क्ष्यो वरिष्ठनेमि, स्वस्ति नो बृहस्पतिर्दधातु। प्रेकदश्वा मरुतः पृश्निमातरः सुभञ्जावानो विदथे कुजग्मयाः अग्ने जिवामनवः सूरचक्षसो विश्वेनो देवा हवशागमन्निहा भद्रं कर्णेभिः शृणुयाम देवा भद्रं वसेमाक्षभिजत्राः स्थिरैरङ्गैस्तुष्टुवागुंसस्तनोर्विव्यसेमहि देवहितं जदायुः शतमिन्नु शरदो अन्ति देवा जत्रानशगराजरसन्दनूनां मा पुत्रासो जत्र पितरो भवन्ति मानो मध्यारीरिकतायुर्गन्तोः अदितिर्द्योरदितिरन्तरिक्षमदितिर्माता स पिता स पुत्रः विश्वै देवा अदितिः पञ्चजना अदितिर्जातमदितिर्जनित्वम्। ॐ द्योः शान्तिरन्तरिक्षगुं शान्तिः पृथिवी शान्तिरापः शान्तिरोषधयः शान्तिः वनस्पतयः शान्तिर्विश्वै देवाः शान्तिर्ब्रह्म शान्तिः सर्वगुं शान्तिः शान्तिरेव शान्तिः श्यामा शान्तिरेधि यतः समीहसे ततो नो अभयं कुरु सन्नः कुरु प्रजाभ्यो भयन्नः पशुभ्यः विश्वानि देव सवितदुरितानि परासुवा जद्भद्रान्तन्नया सुवः। सभी लोग बोलेंगे आप लोग सुशांतिर भवतु सर्वा अरिष्ट ग्रह दुख दारिद्र्य कलेश विघ्न बाधा पीड़ा सुशांतिर्भवतु। ओम भूर्भुवः स्वाहा श्रीमन्महागणाधिपतये नमः। वहीं पे शिवलिंग में चढ़ा दीजिए पार्थिव में, और पुनः चावल ले लीजिए और दो दो दाना नमक का उच्चारण करते हुए उसी शिव जी के ऊपर चढ़ाते जाएंगे। हेलो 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 चले चले। ओम श्रीमन्महागणाधिपतये नमः। ॐ लक्ष्मीनारायणाभ्यां नमः। ॐ उमामहेश्वराभ्यां नमः। ॐ वाणीहिरण्यगर्भाभ्यां नमः। ॐ सचीपुरन्दराभ्यां नमः। ॐ इष्टदेवताभ्यो नमः। ॐ कुलदेवताभ्यो नमः। ॐ स्थानदेवताभ्यो नमः। ॐ वास्तुदेवताभ्यो नमः। ॐ सर्वेभ्यो देवेभ्यो नमः। ॐ सप्तसागरेभ्यो नमः। ॐ सप्तनदीभ्यो नमः। श्री संत वैष्णवाचार्य चरण कमलेभ्यो नमः। ॐ श्री पार्थिवलिंग देवताभ्यो नमः। ॐ गंगणपतये नमः। ॐ नंदीश्वराय नमः। ॐ गौर्यै देव्याय नमः। ॐ गणनाथाय नमः। ॐ कुबेराय नमः। ॐ नागराजाय नमः। ॐ एतत् प्रधान देवता ॐ भूर्भुवः स्वः श्री भगवते श्री त्र्यंबकेश्वर श्री पार्थिव लिंग देवताभ्यो नमः। पुनः चावल, पुष्प, बिलपत्र, जल और कुछ दक्षिणा रख लीजिए संकल्प के लिए। चलिए सभी लोग रख लिए। अथ ध्यानम भगवान भोले बाबा का ध्यान करते हुए अपने मन में जो भी भाव है वो भाव रख करके भगवान की पूजन का संकल्प करें और एक लक्ष्य जपम पूजम, मतलब कोई भी एक लक्ष्य लेकर के एक साधना करके कोई भी हम पूजा पाठ कर्म करते हैं तो हमारी पूजा पाठ जो है फलीभूत हमारी सार्थक मानी जाती है। तो एक लक्ष्य लेकर के हम कोई भी पूजा पाठ करें। ओम हरि ओम। अथ ध्यानम, सभी लोग बोलेंगे मेरे साथ। मृत्युंजय महादेवा त्राहि मां शरणागतम, जन्म मृत्यु जरा व्याधि पीड़ितं कर्म बंधनात्। ओम मृत्युंजयाय नमः। तिवारमुच्येत, बोलेंगे सभी लोग। विष्णुर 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 श्रीमद्भागवतो महापुरुषस्य विष्णोराज्ञः प्रवर्तमानस्य अद्य हनीय द्वितीय श्री श्वेतवाराह कल्पे जम्बूद्वीपे भरतखंडे आर्यवर्ते कदेशान्तर्गते कौशलपुरी छत्तीसगढ़ राज्य प्रदेशया दुर्गमंडलांतर्गतया शिवनाथ नद्यो स्थित कशारी डिह सुभाष नगर याम नगरैया नल नाम संवत्सरैया दक्षिणाने हेमंत ऋतौवा मासोत्तमे मासैया मार्गशीर्षमासैया शुभे शुक्ल पक्षैया द्वादशीया तदु उपरांते त्रयोदशीयां महापुण्यतिथौ वा सोमवार वासरान्विताया शुभ नक्षत्रया शुभ योगया अमुक राशि स्थित देव गुरौ शेषेषु ग्रहेषु यथा यथा राशि स्थानेषु सत्सु एवं ग्रह गुणगण विशेषण विशिष्टोऽहं शुभ मांगलिक अवसरोपरि यजमानस्य सर्वे देवी देवता सन्निधौ वा श्री शिव महापुराण देवता सन्निधौ वा अमुक गोत्रोत्पन्नोष्यः। आप लोग अपना अपना गोत्र उच्चारित करें और बोलेंगे। जितने भी बैठे हैं, जितने माताएं हैं, वो अपना नाम लेकर के पीछे में दिव्याहम शब्द उच्चारित करें। जो सपत्नी सहित बैठे हैं वो बोलेंगे सहपत्नी सहिताय, बोलते जाएंगे सभी लोग। ममात्मनः कायिक वाचिक मानसिक सांसार्गिक सकल दोष परि समाप्ति पूर्वकम तथा च श्री सूर्यादि सहित नवग्रहादि ग्रह मंडल देवताः। प्रीत्यर्थाय प्रसन्नार्थाय आशीर्वाद प्राप्त्यर्थम श्री सूर्यादि सहित नवग्रहादि ग्रह मंडल देवता मनो अनुकूल फल प्राप्त्यर्थम तथा च योगिनी महादशायाम सूक्ष्मदशायाम प्रयंतरदशायाम अरिष्टग्रह तेषायाम शुभ शुभ फल प्राप्त्यर्थम ओम भूर्भुवस्व श्री भगवते श्री पार्थेश्वर देवताः प्रीत्यर्थाय प्रसन्नार्थाय आशीर्वाद प्राप्त्यर्थम मम अखंड सौभाग्य दाम्पत्य सुखमय जीवन प्राप्त्यर्थम तथा च सहपुत्रस्य सहपुत्र्यां यश विद्या बुद्धि उच्च शिक्षा लाभाय प्राप्त्यर्थम तथा च मम कर्म क्षेत्रे कार्य क्षेत्रे व्यापार उत्तरोत्तर वृद्धि अर्थलाभाय प्राप्त्यर्थम मम गृहे स्थिर लक्ष्मी प्राप्त्यर्थम अप्राप्त लक्ष्म्याः प्राप्त्यर्थम प्राप्त लक्ष्म्याः चिरकाल संरक्षणार्थम राजद्वारे यशो विजय लाभादि प्राप्त्यर्थम अनेकानेक अभ्युदय फल प्राप्त्यर्थम धर्म अर्थ काम मोक्ष चतुर्विधि पुरुषार्थ अर्थलाभाय प्राप्त्यर्थम तथा च श्री अनेन यथा यज्ञानेन श्री पार्थिव लिंग देवता निर्माण पूजन रुद्रा अभिषेक सह मिलित्वा पूजन अभिषेकाख्यम कर्म अहम संकल्पित करिष्यामि। वहीं पे छोड़ दीजिए। ओम हरि ओम जगजाग्रतो दूरमुदैति दैवं तदुसुप्त तथैवैति दूरंगमं ज्योतिकाञ्ज्योतिरेकं मे मनः शिव संकल्पमस्तु संकल्प संसिद्धिरस्तु सत्या सन्तु मम यजमानस्य कामः इष्टकामनाय प्राप्तरस्तु। पुनः चावल पुष्प ले भगवान गणेश जी महाराज का ध्यान करें। सफेद चावल लेते जाओ, अब शिव जी के ऊपर चढ़ाना है ना। चलिए चावल पुष्प ले लीजिए, भगवान गणेश जी महाराज का ध्यान। ओम हरि ओम गणानां त्वा गणपतिकुं हवामहे प्रियाणां त्वा प्रियपतिकुं हवामहे निधेनां त्वा निधिपतिकुं हवामहे वशो ममाहमजानि कृपदमा त्वमजासि कृपदं मा। ओम महागणपतिर्देवताभ्यो नमो नमः। ध्याये ध्यानं समर्पयामि इति श्री अम्बिका दिव्यायै इति ध्यानम्। ओम हरि ओम अम्बे अम्बिके बालिके नमाने अधिगछना ससति स्वगाः शोभद्रिकाङ्कां पीलवासनिं। ओम भूर्भुवः स्वः श्री अम्बिकायै नमो नमः। आवायामि स्थापयामि पूजयामि। ओम स्वामी कार्तिके देवता इति ध्यानम्। ओम हरि ओम भद्रं कर्णेभिः शृणुयाम देवा भद्रं वसेमाक्षभिजत्राः स्थिरैरङ्गैस्तुष्टुवागुंसस्तनोर्विव्यसेमहि देवहितं जदायुः। ओम श्री स्वामी कार्तिकेय नमः। ध्यानार्थे अवनार्थे अक्षत पुष्पाणि समर्पयामि। श्री नंदीश्वर देवता इति ध्यानम्। जब मैं छोड़ने बोलूं तब छोड़ा करो। ओम हरि ओम सुः शिशानो वृषभो न भीमो घना गणः क्षोभणशरिगणी नाम संग्रन्दनो निमिक एकवीर सदगों सेना अजय साकमिन्द्रः। ओम भूर्भुवः स्वः श्री नंदीश्वर स्वामिने नमः। ध्याये ध्यानं समर्पयामि। ध्यानार्थे अवनार्थे अक्षत पुष्पाणि समर्पयामि। पुनः नागराज भगवान का ध्यान करें। पुनः चावल पुष्प लो। ओम हरि ओम नमोस्तु सर्पेभ्यो जय के च पृथिवी मनोजय अंतरिक्षे जय दिवितेभ्यः। ओम श्री सर्पस्तदेवताभ्यो नमो नमः। नागराजायै नमः। ध्यानार्थे अवनार्थे अक्षत पुष्पाणि समर्पयामि। पिनाक भगवान का त्रिशूल का ध्यान करें। ओम हरि ओम ओम नमोस्तु नीलग्रीवाय सहस्राक्षाय मेढुखे यथो जयस सत्वानो हन्तेभ्यो करन्नमः। ओम पिनाकायै नमः। ध्यानार्थे अवनार्थे अक्षत पुष्पाणि समर्पयामि। अब भगवान शिव जी का ध्यान करें। बिल्वपत्र लेकर के थोड़ी सी अक्षत ले लीजिए। चावल पुष्प ले लिए। ओम अत ध्यानम ध्याये नित्यं महेशं रजतगिरिनिभां चारुचन्द्रावतांसं रत्नाकल्पोज्ज्वलाङ्गं परशुमृगवराभीतिहस्तं प्रसन्नं पद्मासीनं समन्तात् स्तुतं मम गणैर्व्याघ्रकृत्तिं वसानं विश्वाद्यं विश्ववन्द्यं निखिलभयहरं पञ्चवक्त्रां त्रिनेत्रम्। ओम भूर्भुवः स्वाहा। श्री भगवते श्री पार्थेश्वर देवताभ्यो नमो नमः। ध्यानार्थे अवनार्थे अक्षत पुष्पाणि समर्पयामि। ओम हरि ओम मनो ज्योतिर्जुगतामाजस बृहस्पतिर्जनमिमन्दनो त्वरिसञ्जनकों समिमन्दधातु विश्वे देवासयमा धयन्तामों प्रतिष्ठः। जल ले लीजिए, एक ही जने रख लीजिए, कोई भी सामने जो है हाथ पर जल लेकर के रखे रहेंगे। ओम ओम श्री श्री शिव पंचाक्षर मंत्रस्य वामदेव ऋषिः अनुष्टुप् छन्दः श्री सदाशिव देवता ओंकारो बीजा नमः शक्तिः शिवाय इति कीलका मम शाम सदाशिव प्रीत्यर्था न्यासय पार्थिवलिंग पूजने पाठेश्य विनियोगः। वहीं सामने नीचे गिरा दीजिए। हृदयादिन्यासः, जो पुरुष वर्ग है वही लोग न्यास करेंगे। मेरे तरफ ध्यान देते जाइएगा। अपने शरीर की बंधन करना है, एक एक अंगों में भगवानों को बैठाना है। ओम हरि ओम ओम वामदेवर्षै नमः। शिरसि, सिर को स्पर्श करें। ओम अनुष्टुप छंदये नमः। मुखे, मुख को स्पर्श करें। ओम श्री सदाशिवाय देवतायै नमः। हृदय, अपने हृदय को स्पर्श करें। ओम बीजाय नमः। गुह्यो, पीछे वाली भाग, गुह्य स्थान। हस्तो प्रक्षालनम, हाथ धो लीजिए और पुनः फिर जल ले लीजिए। जल लेकर के रखे रहेंगे। ओम ओम अस्य श्री प्राण प्रतिष्ठा मंत्रस्य ब्रह्म विष्णु महेश्वर ऋषयः ऋग्यजो सामनिच्छन्दांसि क्रियामय वपुः प्राणख्य देवता आम बीजं ह्रीं शक्तिः कौम कीलकं देव प्राण प्रतिष्ठापने विनियोगः। वहीं पे छोड़ दीजिए और पुनः मूर्तियों को भगवान शिव जी का जो लिंग है पार्थिव, उनको स्पर्श करना है। एक बिल पत्र हो चाहे पुष्प से। ओम ओम ब्रह्म विष्णु रुद्र ऋषियेभ्यो नमः। शिरसि, भगवान के ऊपर वाली भाग जो लिंग का। ओम ऋग्यजो साम छंदयेभ्यो नमः। मुखे। ओम प्राणख्य देवतायै नमः। हृदि। ओम मां बीजाय नमः। गुह्यो। ह्रीं शक्त्यै नमः। पादयो। ओम कीलकाय नमः सर्वांगेषु, सर से लेके पांव तक के। और पुनः 11 बार भगवान शिव जी का जप करते हुए ओम नमः शिवाय, या ब्राह्मण वर्ण है तो ओम नमः शिवाय, और जो वैश्य शूद्र क्षत्रिय है वो शिवाय नमः। शिवाय अलग बोले, नमः अलग। ओम हरि ओम ओम आम रेम कौम यम रम लम वम सम हम सम सोहम शिव प्राण इह प्राणः। ओम आम रेम कौम यम रम लम वम सम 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 हम सम सोहम जीव यह स्थिताः। ओम आम ह्रीं कौम यम रम लम वम सम हम सम सोहम शिव सर्वेन्द्रियाणि। अब मन में ये भाव रखो कि भगवान जो है अब पूरी तरह प्रतिष्ठा हो गया है, भगवान शिव जी उसमें विराजितमान हो गए हैं। जो भी हम अपने मन में जो भी भाव लेकर के हम पूजा कर रहे हैं, वो भगवान अपने सर्वेंद्रिय से कानों के द्वारा हमारी हर एक बातों को श्रवण करेंगे, उन्हीं के अनुरूप हमें फल की प्राप्ति मिलेगा। और वन मन मनश्चक्षुः, अब भगवान जो है अपने नेत्रों के द्वारा खोल करके हम सबको देखेंगे। श्रोत्र घ्राण जिह्वा, और भगवान को जो भी हम भोग प्रसादी चढ़ाएंगे, भगवान जो है अपने जीवे के द्वारा, मुख के द्वारा उस भोग प्रसादी को ग्रहण करेंगे। पादायुस्थान ही, और भगवान जो है अपने चरणों से चल करके और हमारे घर, हमारे नगर, सबकी रक्षा सुरक्षा, जो भी हमारे गृह है, बाधा जो भी परेशानी है, सबका निवारण करेंगे। यह गच्छा सुखम चीराम तिष्ठन्तु स्वाहा। चावल छोड़ दीजिए। ओम हरि ओम ओम नमस्ते रुद्रमन्यवभूतो दैकवे नमः बाहुभ्यां मुतते नमः जाते रुद्रशिवा तनोरघोरा पापकासनीतया नस्तन्वामय सन्दा गिरिसन्दाभिचाकसीः। अब 4 बार जल से स्नान कराएं। अथ पाद्योपाद्यम हस्तोवर्घ्यम मुखे आचमन्यम सर्वांगे स्नान्यम। 4 बार जल से स्नान कराएं। ओम अथ पाद्योपाद्यम हस्तोवर्घ्यम मुखे आचमन्यम सर्वांगे स्नान्यम। अब एक लोटे की जल से लेकर के धारा लगाएं, उसमें बिल पत्र जरूर लगाएं और बिल पत्र से गिरता रहे शिव जी के ऊपर, डायरेक्ट नहीं गिराना। ओम श्रृंगी से नहीं, लोटे के जल से। ओम हरि ओम ओम नमः संभवाय च मयो भवाय च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च नमो नमः। ओम भूर्भुवः स्वाहा श्री भगवते श्री पार्थेश्वर देवताभ्यो नमो नमः। शुद्धोदक जल स्नानं समर्पयामि। तदु उपरांते पय स्नानम। दूध की धारा दूध से अभिषेक कराएं। एक लोटा दूध ले लीजिए, तांबा वाली कोई पात्र में नहीं लेना दूध। ओम हरि ओम ओम हरि ओम पयः पृथिव्यां पयवोखदेखो पयो दिव्यांतरिक्षे पयोध्याः पयस्वतीः प्रतिशः सन्तु मह्यम्। ओम भूर्भुवः स्वः श्री पार्थेश्वर देवताभ्यो नमो नमः। पय स्नानं समर्पयामि। पुनः शुद्धोदक जल स्नानं। पुनः शुद्ध जल से अब स्नान कराएं भगवान को। शुद्ध जल से। ओम हरि ओम शुद्धबालः सर्वशुद्धबालो मणिबालस्तयास्विनः श्वेतः श्वेताक्षोरुणस्ते रुद्राय पशुपतये कर्णाजामा अवलितरोद्रा नभोरूपाः पार्जन्याः शुद्धोदकजल स्नानं समर्पयामि। दधि स्नानं। दही से स्नान कराए, किसी बर्तन में ले लो। बढ़िया, एक दो जने डालते जाइए, बाकी जो है नीचे हाथ लगा करके बढ़िया भगवान को चारों तरफ मलते जाइए आराम से धीरे धीरे। ओम हरि ओम। ओम दधिक्रावणो वकारिखं जिष्णो स्वस्य वाजिनः सुरभीनो मुखकर्पणायुगं खितारिखतः। ओम श्री भगवते श्री पार्थेश्वर देवताभ्यो नमो नमः। दधि स्नानं समर्पयामि। और पुनः जल से ओम हरि ओम। सुतबालः सर्वसुतबालो मणिबालस्तयास्विनः श्वेतः श्वेताक्षोरुणस्ते रुद्राय पशुपतये कर्णाजामा अवलितरौद्रानभौरूपाः पार्जन्याः। अब मधु स्नानम, भगवान को मधुरा से स्नान कराएं। मधु है। ओम। अभी जल नहीं डालना है। अरे जब एक बार बोल रहा हूँ दही चढ़ाओ तो दही ही चढ़ाना है, जब मधु बोलूं तो मधु चढ़ाओ। ओम हरि ओम। मधुबाल मधुपातारितायते मधुचरन्ति सिन्धवः माध्विर्नः सन्दोखदे मधुनक्तामुतोखसो मधुमत्पार्थिवगुं रजः मधुद्योरस्तु नः पत्ये मधुमानो गावो भवन्तु नः। ओम मधु स्नानं समर्पयामि। अब पूरी तरह लेप करो भगवान के चारों तरफ, अच्छे से शरीर को उनका लेप करो, मलते जाइए बढ़िया से। ओम हरि ओम। घृत स्नानम, अभी मत जल छोड़िए, घृत ले लीजिए, घी से स्नान कराइए भगवान को, लेप लगाइए घी का। ओम हरि ओम। घृतं मिमिक्षे घृतवशदामा अनुक्वाधमा मादय स्वा स्वाहा वृकवा वक्षि हव्यं मह। ओम भूर्भुवः स्वः श्री त्र्यंबके पार्थेश्वर देवताभ्यो नमो नमः। घृत स्नानं समर्पयामि, घृतं लेपयामि। अब जो है एक लोटा जल की धारा दो। ओम हरि ओम। ओम शुद्धबालः सर्वसुतबालो मणिबालसयास्विनः श्वेतः श्वेताक्षोरुणस्ते रुद्राय पशुपतये कर्णाजामा अवलितरौद्रानभौरूपाः पार्जन्याः। शुद्धोदकजलैः स्नानं समर्पयामि। शर्करा स्नानं, शक्कर से स्नान कराएं, हाथ में ले लीजिए और अंजलि में लेकर के उनको दो दो दाना गिराते जाइए। अंजलि में लो शक्कर को और बीच से थोड़ा होल बना करके उसी के नीचे से गिराते जाना है धारा पर। ओम हरि ओम। पागुं सन्दवो गृणाम गृहीतो सिन्द्रायुत्वा जुष्टातमम्। ओम भूर्भुवः स्वः श्री भगवतय श्री पार्थेश्वर देवताभ्यो नमो नमः। शर्करा स्नानं समर्पयामि। पुनः शुद्धोदक जल स्नानं, पुनः शुद्ध जल से स्नान कराए। ओम हरि ओम। सुतबालः सर्वसुतबालो मणिबालस्तयास्विनः श्वेतः श्वेताक्षोरुणस्ते रुद्राय पशुपतये कर्णाजामा अवलितरौद्रानभौरूपाः पार्जन्याः। शुद्धोदकजलैः स्नानं समर्पयामि। पंचामृत स्नानं, भगवान शिव जी को पंचामृत से नाखून डुबा डुबा करके मत चढ़ाओ। ओम हरि ओम। पञ्चनद्याः सरस्वतीमभियन्ति स्रोतसः सरस्वती तु पञ्चदासो देशेद्भव सरिता। ओम भूर्भुवः स्वाहा श्री भगवते श्री त्र्यंबकेश्वराय नमो नमः। श्री पार्थेश्वर देवताभ्यो नमो नमः। पंचामृत स्नानान्ते पुनः शुद्धोदक जल स्नानं, पुनः शुद्धोदक जल से। ओम हरि ओम। सुतबालः सर्वसुतबालो मणिबालस्तयास्विनः श्वेतः श्वेताक्षोरुणस्ते रुद्राय पशुपतये कर्णाजामा अवलितरौद्रानभौरूपाः पार्जन्याः। शुद्धोदक जल स्नानं समर्पयामि। गंधोदक स्नानं, भगवान को गुलाब के जल से स्नान कराओ, थोड़ा सा उसमें इत्र मिला दो और थोड़ा सा गुलाब की पंखुड़ी। ओम। नहीं आते। चले गंधोदक से स्नान कराओ भगवान को। ओम हरे ओम गंधद्वारां दुराधर्षां नित्यपुष्टां करीषिणीं ऐश्वरीं सर्वभूतानां तामिहोपव्यये श्रियम्। ओम श्री पार्थेश्वर देवताभ्यो नमो नमः। गंधोदक स्नानं समर्पयामि। अष्टगंध अष्टगंध से स्नान कराए। ओम हरे त्वां गन्धर्वा घनस्वामेन्द्र स्वां बृहस्पतिः त्वामोखदै सोमो राजा विद्वान् यस्माद्यमुच्यताः। ओम भूर्भुवः स्वः श्री त्र्यम्बकेश्वर स्वामिने नमो नमः। श्री पार्थेश्वर देवताभ्यो नमः। गंधोदक स्नानं समर्पयामि। अथ भस्म स्नानं। चले चले जनेऊ वस्त्र 3 बार लपेटे। ओम हरे सुजातो ज्योतिका सहस्रमवरूथमा सद स्वाहा वासो वग्ने विश्वरूपगो शम्भय स्वाविभावसो। ओम भूर्भुवः स्वाहा। ओम श्री पार्थेश्वर देवताभ्यो नमो नमः। वस्त्रम सुवस्त्रम यज्ञोपवीत। शिव जी को एक जनेऊ चढ़ाओ। ओम नमोस्तु नीलग्रीवाय सहस्राक्षाय मेढुखे यथो जयस सत्वानो हन्तेभ्यो करन्नमः। ओम श्री पार्थेश्वर देवताभ्यो नमो नमः। अब जो है एक पुष्प में अबीर गुलाल लगा करके शिव जी के ऊपर चढ़ाएं। 2 बार आचमन करा दो जनेऊ चढ़ाने के बाद। ओम दुयाचमन्यम जलम समर्पयामि। 2 बार आचमन कराएं। फिर उसके बाद एक पुष्प में अबीर गुलाल लगा करके शिव जी के मस्तक पर चढ़ाएं। ओम हरि त्वां गन्धर्वा घनस्वामेन्द्र स्वां बृहस्पतिः त्वामोखदै सोमो राजा विद्वान् यस्माद्यमुच्यताः। ओम श्री पार्थेश्वर देवताभ्यो नमो नमः। गंधचंदनां समर्पयामि। एक सर के ऊपर में भगवान का बिल पत्र चढ़ाओ जो उत्तर फेस की तरफ रहे। ओम हरि ओम त्रिदलं त्रिगुणाकारं त्रिनेत्रं चतुर्दायुतां त्रिजन्म पापसंहारं बिल्वपत्रं शिवार्पणम्। ओम श्री पार्थेश्वर देवताभ्यो नमो नमः। बिल्वपत्राणि समर्पयामि। अथ नैवेद्यम, एक पूरे शिव परिवार के लिए नैवेद्य चढ़ाओ। अभी श्रृंगार नहीं हो रहा है, अभी बिलपत्र मत चढ़ाओ, बाद में जब श्रृंगार होगा भगवान का बढ़िया से श्रृंगार करना उसे। नैवेद्य लगाएं, बेलपत्र उसमें डाल दीजिए प्रसाद के ऊपर में। ओम हरि वमानाभ्यासीदन्तरिक्षगुं शेष्णोद्योः समवर्तता पद्भ्यां भूमिदशः सूत्रान् तथा लोकान् कल्पयन्नः। ओम भूर्भुवः स्वाहा। श्री भगवते श्री पार्थेश्वर देवताभ्यो नमो नमः। नैवेद्यम बिल्वपत्र अक्षादित नैवेद्यम नैवेद्यामि। नैवेद्यांतैत्रियाचमन्यम। अब शिव परिवार को 3 बार जल से आचमन कराएं। ओम मुखे आचमन्यम जलम समर्पयामि, मुखे आचमन्यम जलम समर्पयामि। हस्तो प्रक्षालनम। अब हाथ जोड़ करके प्रार्थना करें शिव जी से। ओम गंगा तरंग रमणीय जटा कलाप गौरी निरंतर विभूषित वाम भाग नारायण प्रियमनंग मदापहारा वाराणसी पुरपतिं भज विश्वनाथ वाराणसी पुरपतिं भज विश्वनाथ। जटाटवी गलज्जल प्रभाव पावित स्थले गले वलम्बलम्बिताम्बुजङ्गतुङ्गमालिका डम डम डमन्निनाडवाडमर्वयं चकार चण्ड ताण्डवं तनोतु ना शिवा शिवं चकार चण्ड ताण्डवं तनोतु ना शिवा शिवम्। ओम भूर्भुवः स्वः श्री पार्थेश्वर देवताभ्यो नमो नमः। पूजनार्थे प्रार्थना पूर्वकमक्षत पुष्पाणि समर्पयामि। अब दूध की धारा श्रृंगी फंसा लीजिए। चलिए शोर गुल ना करें, बढ़िया भाव से भगवान शिव जी का पूजन करें। और जब तक भगवान शिव जी का अभिषेक चलता रहेगा तब तक निरंतर भगवान का मानसिक रूप से जप करते रहेंगे आप सभी लोग। और मन में जो भी भाव लेकर के आप लोग अभिषेक पूजन कर रहे हैं वो भी भाव भगवान शिव जी से निवेदन करें कि हे भगवान, हमें विशेष हमें वो मनोकामना पूर्ति हो जाए जिस कामना से आपकी अभिषेक पूजन कर रहे हैं। सभी जगह दूध की व्यवस्था कर लीजिए, कहाँ पे दूध नहीं है देख लो। चले हो गया। चले भगवान का नाम जप करते रहिए। पहले न्यास करेंगे, जितने भी पुरुष बंधु हैं वो लोग न्यास करें मेरे साथ, और जितने भी माताएं हैं केवल हाथ जोड़ करके रखा रहेंगे। ओम हरे ओम ओम मनो ज्योतिर्जुगतामाजस बृहस्पतिर्जनमिमन्दनो त्वरिसञ्जनगुं समिमन्दधातो विश्वे देवा सह्यमादयन्तामो प्रतिष्ठा। ओम हृदयाय नमः। हृदय को स्पर्श करें आप लोग। ओम अबोध्यग्निः ब्रह्मन् अबोध्यग्निः समिधा जनानां प्रतिधेनुमिवायति मुखा सम्मा जवा इवा प्रवयामुजिहानः प्रभानवासिस्रतै नाकमक्षाः। ओम शिरस्यै स्वाहा। सिर के ऊपर स्पर्श करें। ओम मूर्धानन्दिवो अरथिं पृथिव्या वैश्वानरमित आजातमग्निं मा कविगुं सम्राजमतिथिं जनामा मा सन्ना पात्रं जनयन्ते वैकः। ओम शिखाय वसट। शिखा स्पर्श करें। ओम मर्माणि ते वर्मणाक्षादयामि सोमस्त्वा राजामृतेनानुवस्तां उरोर्वरीयो वरुणस्ते कृणोतु जयन्तं त्वानुदेवा मदन्तो। ओम कौचाय हुम। दोनों भुजाएं स्पर्श करें। ओम विश्वा तच्चक्षुरुत विश्वतो मुखो विश्वतो बाहुरुत विश्वतस्पाता संबाहुभ्यान्धमति संपतत्रैर्द्यावा भूमे जनयन् देव एकः। ओम नेत्राय वसट। दोनों उंगलियों से नेत्र को स्पर्श करें। ओम मानस्तोके तनये मान आयुखि मानो गोखुमानो वस्वे खुरीरिकः मानो वीरानुद्रभामिनो वधीरे हविग्मन्तः सदमित्वा हवामहे। सभी लोग बोलेंगे मेरे साथ। कालहर कष्टहर दुःखहर दारिद्र्यहर सर्वरोगहर सर्वकंठकहर सर्वदुःखहर हर महादेव शिव शंभो। नमो पार्वती पतये हर हर महादेव। बोले उमा देव की। चले। ओम हरे ओम ओम गणानां त्वा गणपति गं। अभिषेक चालू कर दें, दूध डाल दिए उसमें, अब रुकना नहीं है, निरंतर जब करते रहिए और बीच में किसी को बात नहीं करना है, मौन होकर के अभिषेक करना है सभी को। ओम हरे ओम गणानां त्वा गणपति गं हवामहे प्रियाणां त्वा प्रियपति गं हवामहे निधेनां त्वा निधिपति गं हवामहे वशो ममाहमजानि गर्भधमा त्वमजासि गर्भधं मा गायत्रे तृष्टोप जगत्यानुषुपन्त्या सह प्रियतुष्णेः काकुप्सोचेभिः साम्यान्तु त्वा द्विपदा जा चतुष्पदा त्रिपदा जा चकटपदाः विच्छन्दा जा ससछन्दः सूचीभिः साम्यान्तु त्वा सहसा सह छन्दसावृतः सह प्रमारिकयः सप्तदेव्याः पूर्वे खां बन्धामनुदिशधीरा अन्वालेभिरेरथ्यो नरस्मिन्ना। ॐ जग्जाग्रतो दूरमुदैति दैवं तदुसुप्तस तथैवैति दूरङ्गमञ्ज्योतिकाञ्ज्योतिरेकन्तन मे मनः शिवसङ्कल्पमस्तु येन कर्मण्यपसो मणिखिणो जने कृण्वन्ति विदथे कुधीराः यत्पूर्वं यशवन्तः प्रजानन्तन मे मनः शिवसङ्कल्पमस्तु यत्प्रज्ञानमुचेतो धृत ऋतस्य ज्योतिरन्तर्मृतं प्रजासो जस्मान् ऋते किंचन कर्म क्रियते तन्मे मनः शिवसङ्कल्पमस्तो जेनेदं भूतं भुवनं भव्यात् परिगृहे तममृतेन सर्वं माज्येन जनस्तायते सतहूता तन्मे मनः शिवसङ्कल्पमस्तो जस्मिन् ऋचः सामजो गुंखे जस्मिन् प्रतिष्ठिता रथना। मामा पकड़ेंगे, मामा पकड़ी ना, ते कहाँ पकड़ेंगे? ओम हरे ओम सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपाद सबोमिको सर्वतः कृत्वा चतुष्टदशाङ्गुलं मा पुरुषे वेदकों सर्वं जद्भूतं रसभाव्यं मा भूतामृतत्वशेषानो जदन्यनातिरोहति एतावान् समय मातो एतावान् समय मातो जायाश पुरुषः पादोषेह भवत् पुनः ततो नो ॐ मा ततो विराट जायत विराजो वदे पुरुषः स जातो चरितवशात् भूमिमतो पुरः तस्मात् न्यासरौता समृतं मृगदाज्यं मा पशोस्ताशग्रैवायव्यानारण्य ग्राम्याश्रया तस्मात् न्या सर्वहुतरिचः सामानि च निरे छन्दागुंसि च निरे तस्मात् यदुस्तस्मात् जायता तस्मात् स्वा अजायन्त जे केशो भयादता दावोह च निरे तस्मात् स्वा जाता अजावयः तं जन्यं रहिक प्रोक्षान् पुरुषं जातमग्रताः तेन देव अयजन्त साध्यारिकेशदे यत्पुरुषं व्यददुः कतिदाप्यकल्पयन्नामुखं किमस्यासीत् किं बाहु किमूरो पादा उच्यते ब्राह्मणोऽस्य मुखमासीत् बाहुराजन्यः कृता। ऊर्जो वजायता सोत्रद्वायुः शप्राणशमुखादग्निर्जायताः नाभ्यासीदन्तर्चकों शेष्णोद्योः समवर्तता पद्भ्यां भूमिदिशः श्रोत्रान् तथा लोकाः न कल्पयन्नः यत्पुरुषेण हविका देवाजनमतन्वदा वसन्तोषासीदाजङ्घ्रेक्मैद्मः शरतभिः सप्तास्यासन परिदयस्त्रिः सप्तसमिधाः कृताः देवाजनज्ञन्तन्वाना अवनन् पुरुषं वशुं जनेन जनमयजन्त देवास्तानि धर्माणि प्रथमान्यासन्नास्ते हनाकं महिमानः सचन्दरपूर्वे साध्याः सन्ति देवाः अद्यः समृतः पृथिव्यैरसाश विश्वकर्मणः समवर्तताग्रे तस्य तुष्टा विदधद्रूपमेति तन्मृतस देवत्वमाजानमग्रे वेदाहमेतं पुरुषं महन्तमादित्यवर्णं तमसः परस्ताता त्वमेव विद्युत्वा त्रिमृत्युमेति नान्यः पन्था विद्यते यनाय प्रजापतिश्चरति गर्भे यान्तर्जायमानो बहुधा विजायते तस्य जोनिं परिवसन्ति धीरास्तस्मिन् हतस्तुर्भुवनानि विश्वा जो देवेभ्यात्पति जो देवानां पुरोहितः पूर्वो जो देवेभ्यो जातो नमो रुचाय ब्राह्मये रुचं ब्राह्मं जनयन्तो देवाग्रे तदब्रुवन्नाजस्त्वैवं ब्राह्मणो विद्या दश देवा असन्वसे श्रेष्ठतैलस्वेशवन्या बहुरात्रे पार्श्वेन छत्राणि रूपमश्नो व्याप्तं मयि शरण्यकाणमं मयि खाण सर्वलोकं मयि खाणः हरिः वो मा आसुः शिशानो मृगभो न भीमो घनाघनः शोभणशरिखणीनाम संक्रन्दनो निमिख एकवीरः सदगुंसेना अजय साकमिन्द्रः संक्रन्दनेन निमिखेन जिष्णुना दुत्कारेण दुष्यवनेन धृष्णुना तदिन्द्रेण जयतत् सहध्वञ्जुधो नरेकुहस्ता न विष्णासैको हस्तैसनि विवसे सगुं सृष्ट। पृष्ठा सयुधा इंद्रो गणेन सगुं सृष्टा च सोमपा बाहु सदुग्रा धन्वा प्रतिहिता विरस्ता बृहस्पते परिधीया रथेन रक्षोहमित्रा अपबाधमानः प्रभञ्जन सेनः भ्रमणो जुधा जयन्नस्माकं मेध्याविता रथानां वा बलविन्याय सवीरः प्रवीरः सहस्वान् वाजी सहमानौग्रः अभिवीरो अभिसत्वा सहूजा जयत्रमिन्द्रथा मातिष गोविता गोत्रविदं गोविदं वज्रबाहुञ्जयन्तमजमप्रा मृडन्तमोजसा इमगुं सजाता अनुवीरयद्वमिन्द्रगुं सखायो अनुसगुं रवध्वं वा अभिगोत्राणि सहसा गामानोदयो वीरः शतमन्युरेन्द्रः दुशवनः पृतनाखाणजुध्योऽस्माकगुं सेना अवतु प्रेयसो इन्द्र आसान्येता बृहस्पति दक्षिणा जनः पुर एतु सोमः देवासेनानाम विभञ्जतीनां जयन्तीनां मरुतो जन्त्वग्रह्म इन्द्रस्य विष्णो वरुणस्य राज्ञा आदित्यानां मरुता गुंसदौ ग्रह्म महामनसामुचनां गोखो देवा नाञ्जयता मुदस्थाता उदरेखमगवन्नायुधान्ना सत्वानां मकामना गुंसे उद्रहन् वाजिनां वाजिनानुद्रथानां जयतां जन्तु गोखाः अस्माकमिन्द्रः समृते खुद्वजे खुस्माकञ्जा इखवस्ता जयन्तो अस्माकं वीरा उतरे भवन्तु स्मा उदेवा अवता हवेखोः अमिकाञ्चितं प्रतिलोभयन्ति गृह्णाङ्गान्यपे परेः अभिप्रेः निर्दशुशोकैरन्धेनामित्रास्तमसा सचन्तां वा अवसृष्टा परापदसरभ्यै ब्रह्म सगुंसिते गच्छामित्रां प्रपद्या स्वामामीखां कञ्चनोच्छिकः प्रेता जयत नर इन्द्रो वः सरमजक्षतो उग्रावः सन्तु बाहवो नादृख्या जता सता असोजा सेना मरुतः परेखामभ्यस्तिन ओजसा स्पृदमाना ताङ्गुहता तमसा प्रवते न जथामि अन्यो अन्यन्न जानन्न यत्र बाणः सम्पदन्ति कुमारा विशिखः इव तन्न इन्द्रो बृहस्पतिरतिथिः सर्मजक्षतो विश्वाहा सर्मजक्षतो मर्माणि ते वर्मणाक्षादयामि सोमस्वा राजामृतेनानुवस्तां मा उरोर्वरीयो वरुणस्ते कृणोतु जयन्तन्त्वानुदेवा मदन्तो हरिः ओं मा ॐ बिभ्राट् बृहत् पिबतु सौम्यां मध्वायुन्नपता वविवृतं मा वाता जूतो जो अभिरक्षातित्मना प्रजाः पुपोख पुरुधा विराजते उदुत्यञ्जात वेदसन्देवं वहन्ति केतवः दृशे विश्वस्य सूर्यं मा जेना पावक चक्षसा भुरण्यन्तञ्जना अनु त्वं वरुण पश्यसि देव्यावद्वा आगतगों रथेन सूर्यत्वचा मध्वाजनगों समञ्जाते तं प्रणथाययम्बेन छिद्रं देवानां वा तं प्रणथा पूर्वथा विश्वते मथा ज्येष्ठदातिं बर्हि कदगुस्वर्विदं मा प्रतीचीनां वृजनं दोहसे धुनिमा सुञ्जयन्तमनुया सुवर्धसे अयम्बेन स्वदयत् कृष्णगर्भा ज्योतिजरायुरजसोऽभ्यमाने इमामपाकुं सङ्गमे सूर्यसस्य सुन्ना विप्रामतिभिरिहन्ते चित्रं देवानामुदगाधने चक्षुर्मित्रस्य वरुणस्याग्नेः आप्राद्या वा पृथिवी अन्तरिक्षगों सूर्ये आत्मा जगत्स्तस्तु कशा आनहिडाभिर्विदते सुसस्य विश्वनरः सविता देव एतो अपि जथा जुवानो मत्सतानो विश्वं जगताभिपित्वे मणिका जदत्यकचा वित्रहन्नुदगा अभिसूर्जा सर्वन्ततीन्द्रते वसे ताराणि विश्वतरसतो ज्योतिकृदास्य सूर्याः विश्वमाभासिरोचनं वा तसूर्यस्य देवत्वान्महित्वा मध्याकृतो विततङ्कुं सञ्जभारा जदेदयुक्तहरितः सदसादादात्रिवासस्तनुते सिमस्वे तन्मित्रस्य वरुणस्याग्रे भिचक्षे सूर्यो रूपं कृणुतेभ्यो रूपस्ते अनन्तमन्यदृशदस्य पाजः कृष्णमन्यद्धरितः संभरन्ते वन्महा असे सूर्यवडादित्या महा असे वास्ते सतो महिमापनसते ध्या देव महा असे वसूर्जसवशमहा असि सत्रा देव महा असे मन्हा देवानां सूर्यो पुरोहितो विभुज्योतिरदाभ्यं श्रायन्त इव सूर्यं विश्वेतेन्द्रस भक्षता वसो निजाते जनमान ओजसा स्मृतिभागन्नतिदिमा अद्य देव उदिता सूर्यस निरगुं हसः प्रिपिता निरवध्याता तन्नो मित्रो वरुणो मामहन्तमतिथिः सिन्धुः पृथिवी उदद्योः आकृष्णेन रजसा वृतमानो निवेशयन्नमृतं मर्त्यं च हिरण्येन सविता रथेन देवो जाते भुवनानि पश्यन्न। ॐ हरिः ओं भूर्भुवः स्व। स्वः नमस्ते रुद्रमन्यवतोतैकवे नमः बाहुभ्यां मुतते नमः जाते रुद्रा शिवा तनूरघोरा पापकासने तयानस्तन्वासन्तमया गिरिसन्ताभिचाकसेः जामिकोङ्गिरसन्तहस्ते पिबर्खस्तवे शिवाङ्गिरिततां कुरु माहि गोंसेः पुरुखं जगता शिवेन वचसा त्वा गिरिसाक्षा वदामसे यथा नः सर्वमिजदयक्ष्मग्वं सुमना असता अत्यवोचदधिवक्ता प्रथमो तेभ्यो भिकका अहिश्च सर्वाञ्जं भयं सर्वाश जातु धान्यो धराचेः परासुवा असोजस्ताम्रो अरुणौ तव ब्रूहो सुमङ्गलः जय चैन गुं रुद्रा अभितो दिक्षुश्रिताः सहस्रशो वैका गुं हेडयीमहे असोजो वशर्वति नीलग्रीवो विलोहितः उतैनं गोपा अदृशन्नदिशन्नुदहार्जः सदृष्टो मृडयातिनः नमोऽस्तु नीलग्रीवाय सहस्राक्षाय मेढुके अथो जेयस सत्वानो हन्तेभ्यो करन् नमः प्रमुञ्च धन्वनस्तुमुभयोराज्ञोर्जां मा जासते हस्तैकवः पराता भगवो बपा विजन्धनुः कवृतिनो विशल्यो बाणवा उताने सन्न सजा इकव आपुरुषनिखङ्गदेः जाते हे तैं मे तुष्टमास्ते बभूवते धनुः तयास्मान् विश्वतस्वमयस्मया परिभुजा परिते धन्वनो हेतिरस्मान् विनतु विश्वतः अथो जे गुदिस्तवारे अस्मन्निधेहि तं मा अवतत धनुष्कों सहस्राक्षसते खुदे निसर्जशल्यानां मुखा शिवो नः सुमना भवा नमस्तायुधायान्नातताय दृष्णवे उभाभ्यामुतते नमो बाहुभ्यां तव धन्वने मानो महन्तमुतमानो अर्वकं मान उच्छन्तमुतमान उच्छितं मा मानो वधीः पितरं मोतमातरं मानः प्रियास्तन्वो रुद्रेरिखः मानस्तोके तनये मान आयुखिमानो गोखुमानो अस्वे कुरीरिखः मानो वीरानुद्रभामिनो बधीरे हविमन्तः सदमित्वा हवामहे नमो हिरण्यबाहुवे सेनान्ये दिशां च पतये नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनां पतये नमो नमः सक्विञ्जराय त्विकेमते पथीनां पतये नमो नमो हरिकेशायो पवीतिने पुष्टानां पतये नमो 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 बब्लुषाय प्यातिने नानां पतये नमो नमो भवस्य हेते जगतां पतये नमो नमो रुद्राय तायिने क्षेत्राणां पतये नमो नमः सूताय हन्तैवनानां पतये नमो नमो रोहिताय सपतये वृक्षाणां पतये नमो नमो भुवन्तये वारिवस्कृतायो खदीनां पतये नमो नमो मन्त्रिणे वाणिजाय कक्षाणां पतये नमो नमः उच्चैर्गोखाय क्रन्दयते पथीनां पतये नमो नमः नमः कृष्णाय तया धावते सत्त्वानां पतये नमो नमः सहमानाय निव्याधिन आव्याधिनीनां पतये नमो नमो निखङ्गिणे काकुभायस्तेनानां पतये नमो नमो निचरवे परिचराय रण्यानां पतये नमो नमो वञ्चते परिवञ्चते स्थायोनां पतये नमो नमो निखङ्गिण एकोधिमते तस्कराणां पतये नमो नमः श्रीकायुभ्यो जिघागुं सद्भ्यो मुष्णतां पतये नमो नमो श्रीमद्भ्यो नक्ताञ्जरभ्यो विकृन्तानां पतये नमः नमः उष्णे खिळे गिरिचराय कुलोञ्चानां पतये नमो नमः एकुमद्भ्यो धन्वायिभ्यः शवो नमो नमः आतन्वानेभ्यः प्रतिददानेभ्यः शवो नमो नमः आयशद्भ्यो सद्भ्यः शवो नमो नमो विसृजद्भ्यो विद्याभ्यः शवो नमो नमः स्वापद्भ्यो जाग्रद्भ्यः शवो नमो नमः शयानेभ्यः आसीनेभ्यः शवो नमो नमः शिष्टद्भ्यो धावद्भ्यः शवो नमो नमः सभाभ्यः सभापतिभ्यः शवो नमो नमो स्वेभ्यो स्वपतिभ्यः शवो नमो नमः आभ्याधिनेभ्यो विद्यान्तिभ्यः शवो नमो नमः उग्राभ्यस्त्रिगो महतेभ्यः शवो नमो नमो गणेभ्यो गणपतिभ्यः शवो नमो नमो भ्रातेभ्यो भ्रातपतिभ्यः शवो नमो नमो गृसेभ्यो गृसपतिभ्यः शवो नमो नमो विरूपेभ्यो विस्वरूपेभ्यः शवो नमो नमः सेनाभ्यः सेनानिभ्यः शवो नमो नमो अरथेभ्यो अरथेभ्यः शवो नमो नमः चतुर्भ्यः सङ्ग्रहेतृभ्यः शवो नमो नमो महद्भ्यो अर्वकेभ्यः शवो नमो नमः नमस्तच्छाभ्यो रथकारेभ्यः शवो नमो नमः कुलालेभ्यः करमरेभ्यः शवो नमो नमो निकातेभ्यः पुञ्जिष्ठभ्यः शवो नमो नमः स्वानिभ्यो मृगभ्यः शवो नमो नमः स्वभाभ्यः स्वपतिभ्यः शवो नमो नमो भवाय च रुद्राय च नमः शर्वाय च वसवदये च नमो नीलग्रीवाय च सितकण्ठाय च नमः कवर्दिने च युक्तकेशाय च नमः सहस्राक्षाय च सतां धन्वने च नमो गिरिशयाय च शिवविष्टाय च नमो मेदुश्रामाय च कोमते च नमो ह्रस्वाय य च वामनाय च नमो बृहते च वर्गीयसे च नमो वृद्धाय च। च सवृधे च नमो अग्राय च प्रथमाय च नमः आसवे च जिराय च नमः शीघ्राय च शिव्याय च नमः ऊर्म्याय च वस्मन्याय च नमो नादेयाय च दिव्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च परजाय च नमो मध्यमाय च प्रगल्भाय च नमो जघन्याय च बुध्नाय च नमः नमः शोभ्याय च पतिसर्जाय च नमो क्षेम्याय च नमः श्लोक्याय च वस्मन्याय च नमो वज्राय च खल्याय च नमो वन्याय च कक्षाय च नमः स्रवाय च प्रतिस्रवाय च नमः आसुखेणाय च सुरथाय च नमः सूराय च वभेदिने च नमो बिल्मिने च कवचिने च नमो वर्मिणे च वरुथिने च नमः श्रुताय च सुतसेनाय च नमो दुन्दुभ्याय च हनन्याय च नमो धृष्णवे च प्रमिषाय च नमो निखङ्गिणे च खुदिमते च नमस्ते क्ष्णवे चायुधिने च नमः स्वायुधाय च सुधन्वने च नमः सुत्याय च पत्याय च नमः काट्याय च निप्याय च नमः कुल्याय च सरस्याय च नमो नादेयाय च वैसन्ताय च नमः नमः गोप्याय च वाट्याय च नमो वेद्याय च तप्याय च नमो मेघ्याय च विद्युत्याय च नमो वर्ख्याय च नमो वात्याय च रेक्ष्म्याय च नमो वास्तव्याय च वास्तुपाय च नमः सोमाय च रुद्राय च नमस्ताम्राय च रूढाय च नमः शङ्घवे च पशुपतये च नमः उग्राय च भीमाय च नमो ग्रे वधाय च दूरे वधाय च नमो हन्त्रे च हनीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्ताराय नमः सम्भवाय च मयो भवाय च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमः पार्याय च वार्याय च नमः प्रतरणाय चोत्तरणाय नमस्तेऽर्थाय च कुल्याय च नमः सख्याय च पेण्ड्याय च नमः नमः सिकत्याय च प्रवाच्याय च नमः किग्वंशिलाय च क्षणाय च नमः कवर्धिने च पुलस्तये च नमः हिरण्याय च प्रपत्याय च नमो वाच्याय च गोष्ठ्याय च नमः स्थल्प्याय च गेज्याय च नमः हृदयाय च निवेक्ष्याय च नमः काट्यागवरेष्ठाय च नमः शोक्याय च हृत्याय च नमः पाग्वंसव्याय च रजस्याय च नमो लोप्याय च लोप्याय च नमः ऊर्भ्याय च सौर्भ्याय च नमः पर्णाय च पर्णसदाय च नमः उद्गुरमाण च विघ्नते च नमः आखिदते च प्रखिदते च नमः एकुकृद्भ्यो धनुकृद्भ्यशवो नमो नमो वः किर्केभ्यो देवानागुं हृदयेभ्यो नमो विछिडत्केभ्यो नमः आनहृतेभ्यः द्रापे अन्धसस्पते दरिद्रनील लोहितः आसां प्रजानामेकां वसो नाम भेङ्ग्रो मोचनः किञ्चन ममता हिमा रुद्राय तावसे कवर्धिने छद्वीराय पररामहे मतेः यथा समसद्विपदे चतुष्पदे विश्वं पुष्टं ग्रामे अस्मिन्ननातुरं जाते रुद्रा शिवा तनोः शिवा विश्वाहा भेखजे शिवा रुतसे भेखजे तया नो मृडजीवसे परिणो रुद्रसे हेत्रिवृणतु परित्वेकस्याद्वमतिर्रघायोः अवस्थिरमघवद्भ्यस्तनुक्वामि ढष्टोकातनया मृडा मे दुष्टाम शिवतमा शिवो नः सुमना भव परमे वृक्षा आयुधान्यधाय कृतं वसान अचारपिनाकं प्रवदागहे विकृद्रविलोहिता नमस्ते अस्तु भगवः जास्ते सहस्रगोमेतयो वन्तुतः सहस्राणि सहस्रबाहोस्तव हेतयः मेशानो भव पराचीना मुखाकृते असंख्याता सहस्राणि सौम्याम्मा मानितमसे अस्मिन् महत्रणवेन्तरिचे भव अधि तेखागुं सहस्रयोजने वधन्वानितमसे नीलग्रीवाः सिद्धकण्ठादिवा रुद्रा उपाश्रिताः तेखागुं सहस्रयोजने वधन्वानितमसे नीलग्रीवाः सिद्धकण्ठाः सर्वाधा क्षमाचराः तेखागुं सहस्रयोजने वधन्वानितमसे जय वृक्षे सुखजरा नीलग्रीवा तेखागुं सहस्रयोजने वधन्वानितमसे तेखागुं सहस्रयोजने वधन्वानितमसे जय पथां पतिरयेक्षलभ्रदा आयुजुदाः तेखागुं सहस्रयोजने वधन्वानितमसे जय तीर्थानि भजरन् दृष्का हस्तानि खङ्गडा तेखागुं सहस्रयोजने वधन्वानितमसे जन्वे कुज्यन्ति पात्रे पिबतो जनान्न तेखागुं सहस्रयोजने वधन्वानितमसे जयेतावन्तशभूयागुं सशतिशो रुद्रा विवस्त्रे। एकागुं सहस्रयोजने वधन्वा नितम्मसे नमो रुद्रेभ्यो जयवद्रे जयखां वर्खमिकवः तेभ्यो दश प्राचीर्दश दक्षिणा दश प्रत्यक्षिर्दशो तेक्षिर्दशोद्वाः तेभ्यो नमो अस्तु तेनो वन्तु तेनो मृडयन्तु ते जन्दिग्मो जसनो द्वेष्टतमेकाञ्जं मे तद्वः नमो रुद्रेभ्यो जयन्तरिक्षे जयखां वातैकवा तेभ्यो दश प्राचीर्दश दक्षिणा दश प्रत्यक्षिर्दशो तेक्षिर्दशोद्वाः तेभ्यो नमो अस्तु तेनो वन्तु तेनो मृडयन्तु ते जन्दिग्मो जसनो द्वेष्टतमेकाञ्जं मे तद्वः नमो रुद्रेभ्यो जयतरिक्षे जय नमो रुद्रेभ्यो जय पृथिव्यां जय खां मन्ममिकवः तेभ्यो दश प्राचीर्दश दक्षिणा दश प्रत्यक्षिर्दशो तेक्षिर्दशोद्वाः तेभ्यो नमो अस्तु तेनो वन्तु तेनो मृडयन्तु ते जन्दिग्मो जसनो द्वेष्टतमेकाञ्जं मे तद्वः। हरिः ओं मा भूर्भुवः स्वः। ॐ वाजशमे प्रसवशमे प्रयतिशमे प्रसीतिशमे धीतिशमे क्रतुशमे स्वरशमे श्लोकशमे श्रवशमे श्रुतिशमे ज्योतिषमे स्वशमे वन्तां मा प्राणश मे पानश मे प्यानश मे शोच मे चेतंज माधीतंज मे वाच मे मनस मे चक्षुष मे श्रोत्रंज मे दक्षस मे बलंज मे जनेन कल्पन्तां मा ओजस मे सा च म आत्मा च मे तनो च मे शर्म च मे वर्म च मे अङ्गानि च मे स्तेन च मे परोगुंख च मे शरीराणि च म आयुष मे जरा च मे जनेन कल्पन्तां मा ज्येष्ठां च माधिपत्यां च मे मन्नु च मे भाम च मे मत्स्य मे भस्य मे जयमा च मे महिमा च मे वरिमा च मे प्रतिमा च मे वर्खिमा च मे दाघ्रिमा च मे वृद्धं च मे वृद्धिश्च मे जनेन कल्पन्तां मा सत्यं च मे श्रद्धा च मे जगच्च मे धनं च मे विश्वं च मे मह च मे क्रीडा च मे मोदश्च मे जातं च मे जनिख्यमानं च मे सूक्तं च मे सुकृतं च मे जनेन कल्पन्तां मा ऋतं च मे मृतं च मे यस्मं च मे नाम यश्च मे जीवातु च मे दीर्घायुत्वं च मे ना मित्रं च मे भयनं च मे सुखनं च मे शयनं च मे सुखा च मे सुदिनं च मे जनेन कल्पन्तां मा जनता च मे धर्ता च मे क्षेम च मे धृतिश्च मे विश्वे च मे महश्च मे संविच्च मे ज्ञात्रश्च मे शोष्य मे प्रशोष्य मे क्षीरं च मे जसश्च मे जनेन कल्पन्तां मा सञ्च मे मयश्च मे प्रियं च मे नुकामश्च मे कामश्च मे सोमनश्च मे भगश्च मे द्रविणं च मे भद्रं च मे श्रेयश्च मे वसी जसश्च मे जनेन कल्पन्तां मा ऊर्च मे सोनृता च मे पयश्च मे रसश्च मे घृतं च मे मधु च मे सगदिश्च मे सपेतिश्च मे कृकिश्च मे विष्टिश्च मे जयत्रं च मे उद्विद्यं च मे जनेन कल्पन्तां मा रयिश्च मे रायश्च मे पुष्टं च मे पुष्टिश्च मे विभु च मे प्रभु च मे पूर्णं च मे पूर्णतरं च मे कुयवं च मे चित्तं च मे नं च मे सुश्च मे जनेन कल्पन्तां मा विद्यं च मे वेद्यं च मे भूतं च मे भौक्या च मे सुगं च मे सुपत्यं च मे ऋद्धं च मे ऋद्धिश्च मे लिप्तं च मे लिप्तिश्च मे मतिश्च मे सुमतिश्च मे जनेन कल्पन्तां मा व्रीहयश्च मे जवा च मे मखा च मे तिलगा च मे मुद्गा च मे कलवा च मे प्रियंगवच्च मे नवच मे श्यामाकाश मे निवारश मे गोधूमाश्च मे मसुराश्च मे जनेन कल्पन्तां मा अस्मा च मे मृतिका च मे गृह्य च मे पर्वता च मे सिकता च मे वनस्पतयश्च मे जसश्च मे हिरण्यं च मे जसश्च मे श्यामं च मे लोहं च मे सीसं च मे त्रिभुजनेन कल्पन्तां मा अग्निश्च मे आपश्च मे वेरुधश्च मे ओखदयश्च मे कृचापच्या च मे कृचापच्या च मे ग्राम्याश्च मे पशवारण्या च मे वित्तं च मे वृत्तिश्च मे भूतं च मे भूतिश्च मे जनेन कल्पन्तां मा वसु च मे वसतिश्च मे कर्म च मे शक्तिश्च मे धर्म च मे एम च मे इत्या च मे गतिश्च मे जनेन कल्पन्तां मा अग्निश्च मे इन्द्रश्च मे सोम च मे इन्द्रश्च मे सविता च मे इन्द्रश्च मे सरस्वती च मे इन्द्रश्च मे पूषा च मे इन्द्रश्च मे बृहस्पति च मे इन्द्रश्च मे जनेन कल्पन्तां मा मित्रश्च मे इन्द्रश्च मे वरुणश्च मे इन्द्रश्च मे धाता च मे इन्द्रश्च मे तुष्टा च मे इन्द्रश्च मे मरुतश्च मे इन्द्रश्च मे विश्वे च मे देवा इन्द्रश्च मे जनेन कल्पन्तां मा पृथ्वी च मे इन्द्रश्च मे अन्तरिक्षं च मे इन्द्रश्च मे द्योश्च मे इन्द्रश्च मे समाश्च मे इन्द्रश्च मे नक्षत्राणि च मा इन्द्रश्च मे दिशश्च मे जनेन कल्पन्तां मा अग्ंसु च मे रश्मिश्च मे दाभ्याश्च मे दिपतिश्च मा उपागुंसश्च मे जन्तायमश्च मे ऐन्द्राय वसश्च मे मैत्रावरुणश्च मे आस्वनीयश्च मे प्रतिवस्थानश्च मे शुक्राश्च मे मन्तिश्च मे जनेन कल्पन्तां मा आग्रयणश्च मे वैश्वा। वैश्वादेव च मे ध्रुव च मे वैश्वानर च मे ऐन्द्राग्न च मे महावैश्वदेव च मे मरुत्वातीया च मे निष्केवल्लया च मे सार्ववितश्च मे सारस्वतश्च मे पार्णीवतश्च मे हार्योजनश्च मे जनेन कल्पन्तां अस्त्रो च मे चमसा च मे वायव्यानि च मे द्रोणकलशश्च मे क्रावाणश्च मे दिखवडे च मे पूतावृषम आध्वनीय च मे वेदिश्च मे बरहि च मे ववृतश्च मे स्वगाकारश्च मे जनेन कल्पन्तां अग्निश्च मे कर्म च मे कर्जश्च मे सूर्यश्च मे प्राणश्च मे स्वमेधश्च मे पृथिवी च मे दितिश्च मे दितिश्च मे द्योश्च मे सकवर्यो दिशश्च मे जनेन कल्पन्तां व्रतं च मृतवश्च मे सम्मसरश्च मे वो राष्ट्रे वोर्विष्टे बृहद्रथन्तरे च मे जनेन कल्पन्तां एका च मे त्रिसा च मे त्रिसा च मे पञ्च च मे पञ्च च मे सप्त च मे सप्त च मे नव च मे नव च मे 11 च मे 11 च मे 13 च मे 13 च मे 15 च मे 15 च मे 17 च मे 17 च मे 19 च मे 19 च मे 21 च मे 21 च मे 23 च मे 23 च मे 25 च मे 25 च मे 27 च मे 27 च मे 29 च मे 29 च मे 31 च मे 31 च मे 33 च मे जनेन कल्पन्तां चस्त्रा च मे ष्टो च मे ष्टो च मे 12 च मे 12 च मे 16 च मे 16 च मे 20 च मे 24 च मे 24 च मे 28 च मे 28 च मे 32 च मे 32 च मे 38 च मे 38 च मे 40 च मे 40 च मे 44 च मे 44 च मे 48 च मे जनेन कल्पन्तां 23 च मे 23 च मे द्वितीयवार च मे द्वितीयो हि च मे 25 च मे 25 च मे 30वार च मे 30वार च मे 30वार च मे 30 हि च मे जनेन कल्पन्तां पष्टवार च मे पष्टो हि च मे उच्छा च मे वसा च मे ऋकवश्च मे वेह च मे नड्वा च मे धेनु च मे जनेन कल्पन्तां वाजाय स्वाहा प्रसवाय स्वाहा बीजाय स्वाहा क्रतवे स्वाहा वशवे स्वाहा रपतये स्वाहा हे मुद्धाय स्वाहा मुद्धाय वैनकुंसिनाय स्वाहा वैनकुंसिनाय आन्ताय ना यहान्ताय भुवनाय स्वाहा भुवनस्पतये स्वाहाधिपतये स्वाहा प्रजापतये स्वाहा यन्तेनान्विताय जनतासि जमन ऊर्जयत्वा वृष्टयत्वा प्रजानां त्वाधिपत्याय आयुर्जनेन कल्पतां प्राणोजनेन कल्पतां चक्षुर्जनेन कल्पतां गोंसोत्राञ्जनेन कल्पतां वाग्जनेन कल्पतां आत्माजनेन कल्पतां चक्षुर्जनेन कल्पतां ब्रह्माजनेन कल्पतां ज्योतिर्जनेन कल्पतां गोंसुर्जनेन कल्पतां कृष्णञ्जनेन कल्पतां जन्नोजनेन कल्पतां स्तोमस्य जुचरिक्षा सामच्छ बृहद्रथन्तरं च श्रुदेवा अगनवामृता अहुं प्रजापतेः प्रजा अभुं वैट् स्वाहा हरिः ॐ त्र्यम्बकं यजामहै सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्युर्मुक्षीयमामृतात्। ॐ स्वस्ति न इन्द्रो वृद्धस्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो वरिष्ठनेमे स्वस्ति नो बृहस्पतिर्दधातु। ॐ पयः पृथिव्यां पयवोखदेको दिव्यान्तरिक्षे पयोध्याः पयस्वती प्रतिशः सन्तु मह्यम्। ॐ विष्णोर्रराटमसि विष्णोः सप्तस्थो विष्णोस्यूरसि विष्णो ध्रुवोऽसि वैष्णवमसि विष्णवे त्वा। ॐ अग्निर्देवता वातो देवता सूरजो देवता चंद्रमा देवता वशवो देवता रुद्रा देवता दित्या देवता मरुतो देवता विश्वे देवा देवता बृहस्पतिर्देवतेन्द्रो देवता वरुणो देवता सद्यो जातं प्रपद्यामि सद्यो जाताय वे नमो नमः। भवे भवे नाति भवे भवस्य मां भवोद्भवाय नमः। वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कलविकरणाय नमो बलविकरणाय नमो बालाय नमः बलप्रथमनाय नमः सर्वभूतदमनाय नमो। मनोन्मनाय नमः। अघोरेभ्यो तघोरेभ्यो घोर घोरतरेभ्यः सर्वेभ्यः सर्वसर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः। तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात्। ईशाना सर्वविद्यानामीश्वरा सर्वभूतानां ब्रह्माधिपतिर्ब्राह्मणोऽधिपतिर्ब्रह्मा शिवो मे अस्तु सदा शिवो। ॐ मा शिवो नामासि स्वदेति स्थापिता नमस्ते अस्तु मामाहि कुंसेः निवर्तयाम्या युकेन्नाद्याय प्रजननाय राजस्पोकाय सुप्रजास्वाय सुविर्जाय। ॐ विश्वानि देव सवितदुरितानि परासुवा जद्भद्रान्तन्नया सुवाह। ॐ द्योः शान्तिरन्तरिक्षगों शान्तिः पृथिवी शान्तिरापः शान्तिरोखदयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्तिब्रह्म शान्तिः सर्वगों शान्तिः शान्तिरेव शान्तिः सामा शान्तिरेते। ॐ सर्वेखां वा एकवेदानां घुम्रसो यस्सां सर्वेखां मेनद्वेदानां घुम्रसेनाभिसिञ्चतिः। नंदी का मुखड़ा बंद करो, अंगूठे से नहीं, ये वाली उंगली से बोलेंगे सभी लोग। ओम शांति शांति शांति। अनेन श्री रुद्राभिषेक कर्मणः श्री भवानी शंकर महारुद्रः प्रियन्तां नमः। ॐ शां सदः शिवार्पणमस्तु। ॐ शां सदः शिवार्पणमस्तु। हाँ वैसे डालो। दूध कितना बाकी रह गया? और बहुत सारे हैं, पी लेंगे क्या दिक्कत है। एक काम चले बढ़िया से शिव जी को साफ जल से स्नान करा दीजिए। फिर वो परात का जो जल वाला अभिषेक है उसको किसी बाल्टी में डाल दीजिए। चले उसका बिल पत्र वगैरह सारा चीज हटा दो। अभी चढ़ाना नहीं है, बिल पत्र वगैरह रखिए रहे, बाद में चढ़ाएंगे श्रृंगार के समय। तो रख दीजिए प्लेट में। वहीं पर रख दो बहन, अभी रख दो, बाद में चढ़ा देंगे आपको। भगवान शिव जी देख लिए, टेंशन मत लो। चलो ना साफ करिए उसको, अभी ऊपर में है। बढ़िया साहब साहब ये देखिए। चलो हो गया। अब जो है वो जो फल है उसको निकाल दीजिए। फल को बस निकालो और जो परात का पानी है शिव जी को उठाओ वहां से चौकी समेत। पाटा को उठा लो ऊपर, दो जने पकड़ना, गिरे ना। और कुछ काम है हमन खड़े हन ऊपर के शुरू आदमी के पूरा वो कर व्यवस्था कर। रखिए। चले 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 प्रात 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 देखना आराम से। चले शिव जी को रखिए उनके आसन में। और सबसे पहले वस्त्र मौली धागा का। अब इनको साइड हटा दो। ओम हरि ओम सुजातो ज्योतिका सहसर्मव वरुथमा सद स्वाहा वासो वग्ने विश्वरूपको संवय स्व विभावसोः। ओम भूर्भुवः स्वः श्री पार्थेश्वर देवताभ्यो नमो नमः। वस्त्रं समर्पयामि। यज्ञोपवीतं जनेऊ पहना दो। ओम हरि वामोकदेः प्रतिमोदध्वं वशवतेः प्रजोवरेः अस्वाइव सजितवरे वीरुदाः पारिष्णवाः। अब ध्यान दे के सुन लीजिए, अब भगवान का श्रृंगार हो रहा है और श्रृंगार होने के बाद फिर से कोई जल दूध नहीं चढ़ाएंगे। हम जब कोई श्रृंगार करें, हम पर कोई धूल फेंकेगा तो कैसा लगेगा? चलो चलो हो गया। और जितने आप लोग बेलपत्र पुष्प जो लाए हैं सब खड़ा हो जाइए, यहीं पे बैठे रहिए और ला करके मैं 108 भगवान का नाम उच्चारण करते जाऊंगा। आप लोग नमा नमा बोल करके अपने सामने किसी पेपर वगैरह में या डायरेक्ट जिसका हाथ पहुंच जा रहा है वो सामने शिव जी में चढ़ाए। और जितना भी जो भी मंजरी हो गया, शमी पत्र हो गया, फूल हो गया, बेलपत्र हो गया, बस नमा नमा बोल करके अर्चन करते जाना है भगवान शिव जी को। लास्ट में फूल ला देवे सब, गुलाब का लास्ट में इनके ऊपर सजाएंगे। चले चले भगवान शिव जी का एक एक अंग का अर्चना करते जाएंगे और कोई मौन होकर के पूजा कीजिए, आप लोग ज्यादा बात ना करें। थोड़ी देर बाद यहाँ यज्ञ का कार्यक्रम भी होने होगा, तो उस समय आप लोग सभी लोग सम्मिलित हो इसमें। फिर उसके बाद जस्ट भंडारा भी है। ओम हरे वाम ओम ईशानाय नमः, पादो पूज्यामि नमः, शंकराय नमः, जंगई नमः। चढ़ाते जाइए, अर्चना करते जाइए, रुकना नहीं है और मौन होकर के पूजा करें। ओम शूलपाणाय नमः, गुल्फै नमः, शंभवे नमः, कटे नमः, स्वयंभुवे नमः, गुह्यं नमः, महादेवाय नमः, नाभिं नमः, विश्वकर्तै नमः, उद्रं नमः, सर्वतोमुखाय नमः, पार्श्वे पूज्यामि। ओम स्तनो नमः, ओम नीलकंठाय नमः, ओम शिवात्मन्यै नमः, ओम त्रिनेत्राय नेत्राय नमः, नागभूषणाय शिराय नमः, देवादिदेवाय महादेवाय नमः, अघोराय नमः, पशुपतये नमः, शिवाय नमः, विरूपाय नमः, विरूपाय नमः, त्र्यंबकाय नमः, भैरवाय नमः, कवर्तिन्यै नमः, शूलपाणाय नमः, ओम ईशानाय नमः, ओम महेशाय नमः, ओम उमाय नमः, ओम शंकर प्रियाय नमः, पार्वत्यै नमः, गौर्याय नमः, कालये नमः, कालिन्द्यै नमः, ओम कोटाय नमः, ओम विश्वधारिण्यै नमः, ओम हां नमः, ओम ह्रीं नमः, ओम गंगादेव्याय नमः, ओम गणपतये नमः, ओम कार्तिकाय नमः, ओम पुष्पदंताय नमः, ओम कपर्दिने नमः, ओम भैरवाय नमः, ओम शूलपाणाय नमः, ओम ईश्वराय नमः, ओम दंडपाणाय नमः, ओम नंदिन्यै नमः, ओम महाकालाय नमः, ओम शिवाय नमः, महेश्वराय नमः, शंभवे नमः, पिनाकिने नमः, शशिशेखराय नमः, वामदेवाय नमः, विरूपाक्षाय नमः, कपर्दिने नमः, नीललोहिताय नमः, ओम शंकराय नमः, ओम शूलपाणाय नमः, ओम खड्वांगिने नमः, ओम विष्णुवल्लभाय नमः, ओम शिवविष्टाय नमः, ओम अंबिकानाथाय नमः, ओम श्रीकंठाय नमः, ओम भक्तवत्सलाय नमः, ओम भवाय नमः, ओम सर्वाय नमः, ओम त्रिलोकिसाय नमः, श्रीकंठाय नमः, ओम शिवप्रियाय नमः, ओम उग्राय नमः, ओम कपालिन्यै नमः, ओम कौमार्यै नमः, ओम अंधकासुरसूदनाय नमः। ओम गंगाधराय नमः। ओम ललाटाक्षाय नमः। ओम कालकालाय नमः। ओम कृपानिध्याय नमः। ओम भीमाय नमः। ओम वर्षवस्ताय नमः। ओम मृगपाणाय नमः। ओम जटाधाराय नमः। ओम कैलासवासिन्यै नमः। ओम कौचिन्यै नमः। ओम कठोराय नमः। ओम त्रिपुरांतकाय नमः। ओम ऋशंकाय नमः। ओम विश्वारूढ़ाय नमः। ओम भस्मोतुलतविग्रहाय नमः। ओम श्यामप्रियाय नमः। ओम स्वरमयाय नमः। ओम त्रिमूर्तये नमः। ओम अश्वनीश्वराय नमः। ओम सर्वज्ञाय नमः। ओम परमात्मन्यै नमः। ओम सोम सूर्याग्निलोचनाय नमः। ओम हविखे नमः। ओम यज्ञमायाय नमः। ओम पंचवक्त्राय नमः। ओम सदाशिवाय नमः। ओम विश्वेश्वराय नमः। ओम वीरभद्राय नमः। ओम गणनाथाय नमः। ओम प्रजापतये नमः। ओम हिरण्यरस्य नमः। ओम दुर्धर्षाय नमः। गिरीशाय नमः। गिरीशाय नमः। अनघाय नमः। भुजंगभूषणाय नमः। भर्गाय नमः। गिरिधन्वन्ये नमः। गिरिप्रियाय नमः। ओम अष्टमूर्तये नमः। अनेकात्मन्ये नमः। ओम सात्विकाय नमः। शुभ विग्रहाय नमः। शाश्वताय नमः। खड्गपरशवे नमः। ओम अजाय नमः। पाशविमोकाय नमः। कृतिवासाय नमः। पुरारत्यै नमः। ओम भगवत्यै नमः। ओम रत्मदीपाय नमः। मृत्युंजयाय नमः। सूक्ष्मतनवे नमः। जगद्व्यापिन्यै नमः। ओम जगद्गुरुवे नमः। ओम व्योमकेशाय नमः। महासेनाय नमः। ओम जनकाय नमः। ओम चारुविक्रमाय नमः। ओम रुद्राय नमः। ओम बुधपतये नमः। ओम स्थाणवे नमः। अनिर्बुद्धाय नमः। ओम दिगंबराय नमः। ओम मृडाय नमः। ओम पशुपतये नमः। ओम देवाय नमः। ओम महादेवाय नमः। ओम अव्याय नमः। ओम हर्ये नमः। ओम पुष्पदंत विद्यै नमः। भग्नेत्र विद्यै नमः। अपवर्गप्रदाय नमः। अव्यग्राय नमः। अव्यक्ताय नमः। अनंताय नमः। दक्षाध्वरहराय नमः। सहस्राक्षाय नमः। तारकाय नमः। ओम हाराय नमः। ओम सहस्रवदये नमः। ओम श्री परमेश्वराय नमः। ओम श्रीशां सदाशिवार्पणमस्तु। नानाबिल्वपत्रपुष्पं समर्पयामि। नहीं आ रहा है। अब रखो उस थैले में था, देखो हट तो थैले में देखो, जो थैले में सामान था ना सारा चीज उसी में है। ये और कितने, 2-3 कलर है क्या? नहीं है, एक ही कलर। मैंगो चाहिए? मैंगो, मैंगो का दिन नहीं है। नहीं अभी अभी नीलो पूछा ना जय जय थैलम पूछना हाँ लूँगा ना, बैठ के लेंगे, ये यहीं रहेगा, बैठेंगे ले ले आप आराम से सब कोई। चलो हो गया। फल वगैरह एक थाली में सजाओ, उसमें छेड़छाड़ी मत करो। और अलग से रखो। कहाँ है फल? हलाओ। अलग से थाली का भाव प्लेट मंगा लो। और सभी लोग शिव पूजन होने के बाद, सब अर्पण करने के बाद, आप लोग सब कोई, सब जितने भी भक्त यहाँ उपस्थित है, सभी लोग यज्ञ आहुति के लिए सभी लोग अपने अपने स्थान में बैठ जाइए। अभी थोड़ी देर बाद जस्ट यज्ञ होगा। अरे उसमें नहीं चढ़ाना, क्या सुनते हो? चलिए जजमान लोग यहाँ से उठ करके शिव जी को प्रणाम करके वहां पर चलिए। आप लोग जितने जो जोड़ा में है वो लोग सामने बैठे। पूरा श्रृंगार, वही तो वो श्रृंगार का मतलब है। और मोबाइल में खिंचवाना था, हम भेज दिए। बाबा भेजी ना, ये बाबू। चलिए खड़ा हो जाइए आप लोग। अरे कोई मतलब नहीं। इसको थोड़ा पकड़ना। चलिए चारों तरफ बैठ जाइए। और महाराज उसको मत छेड़ो बोले। चलिए आप लोग उठ करके वहां पर चले।